मुनित्रयं नमस्कृत्य तदुक्ति परिभाव्य वैयाकरणसिद्धान्तौमुदीयं विरचते। अग्रिमसूत्रं तस्मिन्निति निर्दिष्टे पूर्वस्य इति। तस्मिन्निति निर्दिष्टे पूर्वस्य, तस्मिन् इति निर्दिष्टे पूर्वस्य इति चतुष्पदात्मकं सूत्रं विद्यते। अत्र अहं प्रतिसूत्रम् अहम् उक्तवान् अस्मि। प्रतिसूत्रमपि परिभाषासूत्रं नाम परिभाषायाः लक्षणं किं भवति? अनियमे नियमकारित्वं परिभाषायाः लक्षणं। तथा च अनियमे नियमकारित्वं नाम अनियमे यत्र नियमः नास्ति तत्र नियमनं करोति इदं सूत्रम् इत्यर्थः। तद्वदेव अत्रापि सूत्रे पश्यामः। इदानीं तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यस्ति। अस्य उदाहरणं भवति इको यणचि इति सूत्रम्। इको यणचि इत्यत्र किं भवति? तत्र अचि इत्युक्ते अचि इति सप्तम्यन्तपदं वर्तते। तत्र अचि इति सप्तमी निर्देशः कृतः वर्तते। तत्र सप्तमी अर्थात अचि इत्यस्य सप्तम्याः इकः इत्यत्र अन्वेति। इकः इत्यत्र अन्वेति। इदानीम् अचि इत्युक्ते सप्तमी विद्यते। सप्तम्याः लोके तावत् कः अर्थः विद्यते? लोके सप्तम्याः उदाहरणार्थं पश्यामः। भूतले घटः अस्ति इति वदामः। भूतले घटः अस्ति इति यदि वदामः तर्हि अस्माकम् एवं ज्ञानं जायते, भूतलम् आधारभूतं वर्तते, घटः आधेयः वर्तते इति। एवञ्च आधार आधेयभावः तत्र अस्माकं ज्ञानं भवति। आधाराधेयभावस्य ज्ञानं भवति। तथा च सप्तम्याः बहुत्र आधाराधेयभावः कटे आस्ते इत्युक्ते कटः आधारः, एवं तदुपरि यः उपविशति सः आधेयः इत्यभिप्रायः। एवञ्च सर्वत्रापि एवमेव भवति। अत्रापि यदि सप्तमी विद्यते, अचि इति सप्तमी विद्यते, कुत्र अन्वेति इत्युक्ते सप्तम्याः इकः इत्यत्र अन्वयः भवति इत्यर्थः। तथा च इकः इत्यत्र अन्वयः भवति चेत् तर्हि किं स्यात्? अज्वर्णे विद्यमानः इग्वर्णः इत्यर्थः स्यात्। अज्वर्णे विद्यमानः इग्वर्णः यदि अज्वर्णे इग्वर्णः भवति वा? परन्तु तथा लोके कुत्रचिदपि नास्ति। कुतः? एकस्मिन् वर्णे वर्णान्तरं विद्यते इति अनुभवः कुत्रापि वर्तते वा? नास्त्येव तादृश अनुभवः। एकस्मिन् वर्णे वर्णस्य उपरि वर्णः इति अस्ति वा? वर्णात् अनन्तरं वा वर्णः भवति, वर्णात् पूर्वं वा वर्णः भवति, न तु वर्णस्य उपरि वर्णः भवति। अतः एकस्मिन् वर्णे वर्णान्तरं विद्यते इति वक्तुं न शक्यते, तादृश अनुभव अभावात्। अतः अत्र सप्तम्याः आधाराधेयभावः अर्थः इति वक्तुं न शक्नुमः। एवञ्च कः अर्थः इत्युक्ते अत्र विद्यमानसप्तमी औपश्लेषिकसप्तमी इति वदामः। औपश्लेषिकसप्तमी इति अर्थात् उपस्थेषु, उपस्थः नाम सम्बन्धः इत्यर्थः। सम्बन्धः इत्यर्थः। तथा च अत्र यः अर्थः भवति अचि इत्युक्ते अचि इति सप्तम्याः इकः अन्वेति, इग्वर्णस्य अन्वयः भवति इत्युक्ते अजुपश्लिष्टस्य इग्वर्णस्य इत्यभिप्रायः। उपश्लिष्टः नाम सामीप्यसम्बन्धः अर्थः। सामीप्यसम्बन्धः, सामीप्य इति सम्बन्धः। तथा च अर्थात् अचः समीपवर्तिनः इग्वर्णस्य यण् स्यात् इत्यभिप्रायः भवति।
अचः समीपवर्तिनः इग्वर्णस्य यण् स्यात् इत्यभिप्रायः। तथा च अस्य उदाहरणं पश्यामः इदानीम्। उदाहरणं किं भवति? इको यणचि इत्यस्य सुधी उपास्यः इत्युदाहरणं भवति। सुधी उपास्यः इत्यत्र सुधी इत्यत्र ईकारः वर्तते, उपास्यः इत्यत्र उकारः विद्यते। अत्र पश्यतु, किञ्चित् सूत्रार्थं पश्यामः। प्रथमतः तत्र सुधी उपास्यः इत्यस्ति खलु। सुधी उपास्यः इत्यत्र सुधी इत्यत्र अज्विशिष्टस्य अर्थात अत्समीपवर्तिनः इग्वर्णस्य यण् स्यादित्युक्ते सुधी इत्यत्र ईकारः वर्तते, उपास्यः इत्यत्र उकारः वर्तते। तथा च अज्वर्णः नाम कः? सुधी इत्यत्र ईकारः इति वदामि। अनन्तरवर्ती अर्थात तत्समीपवर्ती इग्वर्णः नाम उकारः, उपास्यः इत्यत्र विद्यमान उकारः। तथा च तस्यापि यण् स्यात्, यण् भवितुं शक्यते खलु, तत्र उकारस्य वकारः भवति। अतः तथा च तत्रापि यण् स्यात् इत्यापत्तिः, एकः तत्र विकल्पः। अनन्तरम् इदानीम् अहं वदामि, इदानीम् अच् नाम उकारः, उपास्यः इत्यत्र विद्यमान उकारः, तत्समीपवर्ती इग्वर्णः नाम सुधी इत्यत्र विद्यमान ईकारः, धकारोत्तर ईकारः इत्यपि वक्तुं शक्यते। तथा च तस्यापि यण् स्यादिति। कुतः? अचः समीपवर्तिनः इग्वर्णस्य यण् भवति इत्युक्तत्वात् सुधी इत्यत्र विद्यमान धकारोत्तर ईकारस्यापि स्यादिति। एवमेव तत्र सुधी इत्यत्र धकारोत्तर ईकारः अज्वर्णः, अज्वर्णस्य समीपवर्ती इग्वर्णः नाम सकारोत्तर उकारः, सुधी इत्यत्र विद्यमान सकारोत्तर उकारः अपि भवतु। नाम तत्र धकारस्य व्यवधानं वर्तते, धकारस्य व्यवधानेपि समीपवर्ती इत्येव उक्तवन्तः। समीपवर्ती नाम दूरं नास्ति खलु। अतः अनेकवर्णानां व्यवधाने दूरं भवति, परन्तु अत्र एकवर्णस्य व्यवधाने न दूरं भवति इति कृत्वा सामीप्यं वर्तते इति कृत्वा सुधी इत्यत्र विद्यमान सकारोत्तर उकारस्यापि यण् स्यादित्यापत्तिः स्यात्। तथा च अस्यैव भवति, सुधी इत्यत्र दकारोत्तर ईकारस्यैव भवति यण् इति वक्तुं तत्र किमपि नियामकं नास्ति, नियामकं नास्ति तत्र। अतः तत्र अनियमः सम्प्राप्तः। अनियमे नियमकारिणी भवति परिभाषा। तथा च इदं परिभाषासूत्रं तस्मिन् इति निर्दिष्टे पूर्वस्य इति आरभते इदानीं। तत्र तस्मिन् इति या सप्तमी श्रूयते, तस्मिन् इति सप्तम्याः अयमर्थः शास्त्रे प्रयुक्ता सप्तम्यन्तपदानि इत्यर्थः। शास्त्रे प्रयुक्त सप्तम्यन्त, शास्त्रे प्रयुक्त नाम व्याकरणशास्त्रे यत्र कुत्रापि सूत्रे वा सूत्रार्थे वा वार्तिके वा भाष्ये वा यत्र कुत्रापि सप्तमी विभक्तिः श्रूयते चेत् तादृशपदमेव अर्थः। तस्मिन् इत्यस्य शास्त्रे प्रयुक्त सप्तम्यन्तपदम् इत्यर्थः। सप्तमी तस्मिन् इत्यस्य शास्त्रे प्रयुक्त सप्तम्यन्तपदम् इत्यर्थः। तथा च सप्तम्यन्तपदम् इत्यस्ति। इदानीं तस्मिन् इति इत्यस्ति, इति शब्दः वर्तते। इति शब्दः यद्यपि अहं नवेति विभाषा इति सूत्रस्य व्याख्यानकाले इति शब्दस्य पदार्थविपर्यासकृत् इति उक्तवान् अहम्। अर्थात् पदार्थविपर्यासकृत् नाम शब्दपरतया उक्तम् अर्थपरतया करोति, एवं अर्थपरतया उक्तस्य पदस्य शब्दपरतया करोति इति शब्दः इति तत्र उक्तवान् अहं। शब्दशास्त्रे इति शब्दप्रयोगे अर्थो ग्राह्यः, अर्थशास्त्रे इति शब्दग्रहणे शब्दो ग्राह्यः इति। तथा च अत्रापि तस्मिन् इत्यस्य कः अर्थः? शास्त्रे प्रयुक्त सप्तम्यन्तपदम् इत्यर्थः।
इदानीम् इति शब्दस्य मेलने इति शब्दस्य अन्वये सति तत्र किं भवति शास्त्रे प्रयुक्तसप्तम्यन्तपदार्थः इत्यभिप्रायः पदस्य अर्थः इदानीं यद्यपि तस्मिन् इति शब्दस्य शास्त्रे प्रयुक्तसप्तम्यन्तपदम् अर्थः इति शब्दसमभिव्याहारात् तत्र शास्त्रे प्रयुक्तसप्तम्यन्तपदार्थः इत्यभिप्रायः अर्थात् पदार्थः नाम सप्तम्यन्त अर्थात् सप्तम्यन्तपदेन उच्यमाने अर्थे इत्यभिप्रायः भवति इदानीं सप्तम्यन्तपदं कुत्र प्रयुक्तं वर्तते शास्त्रे इको यणचि इत्यत्र अचि इत्यत्र सप्तम्यन्तपदं प्रयुक्तं वर्तते तत्र सप्तम्यन्तपदं वर्तते तस्य अर्थः स्वीकरणीयः तस्य अर्थः नाम अचि इत्युक्ते सप्तमी वर्तते खलु अचि इत्युक्ते अज्वर्णेषु विद्यमानवर्णः अर्थात् उकारो वा भवतु अकारो वा भवतु अर्थात् अच् नाम पदं तदर्थः नाम अच्वर्णः एव इदानीं मानसः इत्युक्ते मानसः इति रेकोपरेखाविन्यासः अर्थात् शब्दः सः मानसः इति शब्दः शब्दस्य अर्थः कः भवानेव भवति एवं आर्यन् इति शब्दः तस्य अर्थः भवानेव तथा च तथैव इदानीम् अत्रापि अच् नाम पदं तदर्थः नाम वर्णाः अकार इकार उकार इत्यादि वर्णाः एव भवन्ति तथा च सप्तम्यर्थपदेन उच्यमाने अर्थे इत्यभिप्रायः सञ्जातः तस्मिन् इति शब्दात् तस्मिन् एवं इति शब्दद्वयेन इदानीम् एतादृश अर्थः सम्पन्नः सप्तम्यन्तपदेन उच्यमाने अर्थे इति अनन्तरं विद्यते सूत्रे निर्दिष्टे इति निर्दिष्टे इत्यत्र निर् इति अव्ययं वर्तते निर् इत्यस्य नैरन्तर्यार्थकः विद्यते नैरन्तर्यार्थक निरन्तरम् इत्यभिप्रायः दिशु धातुः अत्र उच्चारणार्थकः अर्थात् नैरन्तर्य उच्चार्यमाणे इत्यभिप्रायः इदानीम् एवं सूत्रार्थः सम्पद्यते नैरन्तर्य उच्चार्यमाणे इत्युक्ते अन्यैः अव्यवधानेन उच्चारिते सति इति अन्यैः अव्यवधानेन उच्चारिते अर्थात् सप्तम इदानीं तस्मिन् इति निर्दिष्टे तस्मिन् इति निर्दिष्टे इत्यस्य एवम् अर्थः सम्पद्यते पदबोध्य अर्थे अव्यवधानेन उच्चारिते सति कार्यं पूर्वस्य इति सूत्रे एव वर्तते पूर्वस्य बोध्यम् इति अर्थः सञ्जायते इदानीं पूर्वोक्त उकारस्यापि यणादेशः भवतु एवं सकारोत्तर उकारस्यापि उपास्यः इत्यत्र उकारस्य वा अथवा सकारोत्तर उकारस्य वा यणादेशः भवतु इति वक्तुं न शक्नुमः तत्र परिहारः भवति कथमिति दृश्यतां तत्र पश्यतु तत्र किं भवति इदानीं सप्तम्यन्तपदबोध्ये अर्थे इदानीं किं भवति अच्समीपवर्ति अच् नाम इदानीं सुधी इत्यत्र विद्यमान ईकारं स्वीकुर्मः अच्समीपवर्ति ईकारसमीपवर्ति अज्वर्णः इग्वर्णः नाम उपास्यः इत्यत्र विद्यमान उकारः तस्य यण् भवति इत्युक्ते तत्र अव्यवधानेन वर्तते इकारस्य अव्यवधानेन अर्थात् समीपे वर्तते इकारस्य समीपे वर्तते परन्तु तत्र किं वक्ति पूर्वस्य बोध्यम् इति नियमनं करोति तथा च पूर्वस्य इत्युक्तत्वात् अत्र न इकारात् उकारः उपास्यः इत्यत्र विद्यमान उकारः ईकारात् परे विद्यते न तु पूर्वे अतः परे विद्यते इति कृत्वा तत्र यणादेशः भवतु इति वक्तुं न शक्यते अतः तत्र वारयितुं शक्यते एवमेव सुधी इत्यत्र सकारोत्तर उकारस्य भवतु इति आक्षेपः कृतः खलु तथापि वक्तुं न शक्यते कुतः इत्युक्ते इदानीं यद्यपि सुधी इत्यत्र धकारोत्तर ईकारः वर्तते अच्वर्णः तत्समीपवर्ती इग्वर्णः नाम सकारोत्तर उकारः भवति परन्तु तत्र
समीपवर्ती एवं पूर्ववर्ती अपि वर्तते परन्तु पूर्वस्य भवति इत्युक्तत्वात् सकारोत्तर उकारस्य भवितुं शक्यते परन्तु किमुक्तवन्तः नैरन्तर्येण उच्चारिते सति इति नैरन्तर्येण उच्चारिते सति इत्युक्ते अर्थात् अव्यवधानेन उच्चारिते इति अव्यवधानं नाम तदा एव भवति अव्यवधानं वर्णान्तरेण व्यवधानं यदा न भवति परन्तु सुधी इत्यत्र सकारोत्तर उकारादनन्तरं धकारस्य व्यवधानं वर्तते अतः धकारस्य व्यवधानसत्वात् तत्रापि सुधी इत्यत्र सकारोत्तर उकारस्यापि एषः यणादेशः भवतु इति वक्तुं न शक्नुमः परन्तु सुधी इत्यत्र ईकारस्य भवति कुतः इदानीम् अच् नाम उपास्यः इत्यत्र विद्यमान उकारः अत्समीपवर्ती इग्वर्णः नाम सुधी इत्यत्र विद्यमान ईकारः तथा च तत्र अव्यवधानेन पूर्वं वर्तते इति कृत्वा अन्यैः वर्णैः व्यवधानं नास्ति तथा च पूर्वे अथवा पूर्वस्मिन् वर्तते इति कृत्वा पूर्वस्य विद्यमानस्य पूर्वस्य इग्वर्णस्य अर्थात् ईकारस्य यणादेशः भवति इति कृत्वा तत्र सुध्युपास्यः इति रूपं सिद्ध्यति इत्यभिप्रायः अतः अत्र एवं व्याख्यानं कर्तव्यम् इत्यभिप्रायः तथा च सूत्रार्थं पश्यन्तु इदानीं सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य पूर्वस्य बोध्यं तत्र सप्तमी निर्देशेन अर्थात् तस्मिन्निति इति शब्दात् यः अर्थः सम्पन्नः तस्य फलितार्थः अत्र उक्तवन्तः फलितार्थ सप्तमी निर्देशेन विधीयमानं कार्यम् इत्यादि एवञ्च वर्णान्तर निर्दिष्टे इत्यनेन वर्णान्तरेण अव्यवहितस्य अव्यवधानेन उच्चारितस्य पूर्वस्य इत्युक्ते सुधी इत्यत्र धकारोत्तर ईकारस्य बोध्यम् इत्युक्ते तत्रैव भवति इति नियमनं करोति इदं सूत्रम् अतः इदं परिभाषासूत्रम् इति कथ्यते इत्यभिप्रायः अवगतं वा भवतु रात्रौ मिलामः 9:00 चिन्तनं वदतु भवतु व्यासाय भवनाशाय श्रीशाय नमो नमः तपस्वाध्याय शुश्रूषा कृष्णपूजा वन्दे हरे नमः।